अथ श्रीगोश्रीपुरेश श्रीवेङ्कटेशभुजङ्गप्रयातं विधिशेन्द्रवृन्दारकैपूजिताङ्घ्रिं मरुत्पुत्रपक्षीन्द्रविघ्नेशसेव्यं नतं पुत्रवत्पालयन्तं दयालुं भजे वेङ्कटेशं रमेशं सुरेशं मुरारिं सुरारीन्द्रवंशप्रणाशम् अघारिं नदाघोगनाशं प्रकाशं सदानन्दमीशं चिदाकाशवासं भजे वेङ्कटेशं रमेशं सुरेशं पवित्रं चरित्रं विचित्रं तु यस्य श्रुतं श्रद्धया चिन्तितं कीर्तितं च ददातीशभक्तिं मनोवाञ्छितं तं भजे वेङ्कटेशं रमेशं सुरेशं प्रभुं पद्मनाभं विभुं विश्वनाथं रमावल्लभं माधवं चित्प्रकाशं गुरूणां गुरुं शाश्वतं शाश्वतानां भजे वेङ्कटेशं रमेशं सुरेशं सतां पोषणं शासकं दुर्जनानां हरिं शोभनं सज्जनानां शरण्यं दयापूर्णनेत्रं धराश्रीकळत्रं भजे वेङ्कटेशं रमेशं सुरेशं मनोज्ञं शरीरं वरेण्यं च दिव्यं सुरे किन्नरे सेवितं योगिवर्येः प्रसन्नं मुखं यस्य माङ्गल्यदं तं भजे वेङ्कटेशं रमेशं सुरेशं स्वभक्तेष्टदानोत्सुकं भक्तिगम्यं नितान्तोद्धृतं भक्तकष्टप्रणाशे महोदार्यसौशील्यवात्सल्यपूर्णं भजे वेङ्कटेशं रमेशं सुरेशं सुपर्णेतु हैमेधिरूढं मनोज्ञं महाविष्णुयागोत्सवे माधवस्य महारत्नभूषातिरम्यं प्रसन्नं भजे वेङ्कटेशं रमेशं सुरेशं द्विजयगौडसारस्वतेर्याचितोऽयं पुरे गोश्रीयाख्ये स्वभक्तेष्टदाता शुभे मन्दिरे पूजितो देवदेवो नमो वेङ्कटेशप्रसन्नोऽस्तु नित्यं काशीमठीयसुकृतीन्द्रयतीन्द्रपाद शिष्येन निर्मितमिदं स्तवनं पवित्रं गोश्रीपुरेशवरवेङ्कटनायकस्य भक्तिं लभेत् मनुजो प्रपठन् मुरारेः इति श्रीमत्सुधीन्द्रतीर्थकृतं श्रीवेङ्कटेशभुजङ्गप्रयातं सम्पूर्णम्।